നമസ്കാരം കേരളത്തിൻ്റെ നവോത്ഥാന നായകനായ ശ്രീനാരായണ ഗുരു ഗണപതിയെ സ്തുതിച്ചു എഴുതിയ എട്ട് ശ്ലോകങ്ങളടങ്ങിയ കൃതിയാണ് വിനായകാഷ്ടകം ഇന്നിവിടെ പാരായണം ചെയ്യുന്നത് വിനായകാഷ്ടം ദേവ വൃന്ദം ലസദ്വേദകന്ദം ശിരീമിന്ദും ശ്രുതശ്രീമുകുന്ദം बृहच्चारुतुन्दं स्तुतश्रीसनन्दं जडाहीन्द्रकुन्दं भजेभीष्टसन्दं किलद्देवगोत्रं कनद्धेमगात्रं सदानन्दमात्रं महाभक्तमित्रं शरच्चन्द्रवक्त्रं त्रयीभूतपात्रम् समस्तार्तिदात्रं भजे शक्तिपुत्रं गलद्दानमालं चलद्भोगिमालं गलाम्भोधकालं सदा दानशीलं सुरारादिकालं महेशात्मबालं लसत्पुण्ड्रफालं भजे लोकमूलम् उरस्तारहारं शरच्चन्द्रहीरं सुरश्रीविचारं हृदार्तारिभारं कडे दानपुरं कलाबिन्दुतारं भजे शैव वीरं करारूढमोक्षं विबद्भङ्गदक्षम् चलत्सारसाक्षं पराशक्तिपक्षं श्रुतामर्त्यवृक्षं सुरारिदृदक्षं परानन्दपक्षं भजे श्रीशिवाक्षं सदाशं सुरेशं सदा पादुमीशं निधानोद्भवं धृतश्रीनिशेषं लसद्दन्तकोशं चलच्चूलपाशं भजे कृतपाशं तदानेकसन्दं सदा दानवन्दं बुधश्रीकरन्दं गजास्यं विभान्दं करात्मीयदन्दं त्रिलोकैकवृन्दम् सुमन्दं परन्दं भजेहं भवन्दं शिवप्रेमपिण्डं परं स्वर्णवर्णं लसद्दन्दखण्डं सदानन्दपूर्णं विवर्णप्रभास्यं धृतस्वर्णभाण्डं चलशारुशुण्ठं भजे दन्दितुण्डम्